शंका सिद्धा शंखाजिदा विधाय नमः। एतानि तुलसीपत्राणि ओम देवकी नंदनाय नमः। एतानि तुलसीपत्राणि ओम श्रीशाय नमः। एतानि तुलसीपत्राणि ओम नंदगोपप्रियात्मजाय नमः। एतानि तुलसीपत्राणि ओम यमुना वेग संहारिणे नमः। एतानि तुलसीपत्राणि ओम बलभद्रप्रियानुजाय नमः। एतानि तुलसीपत्राणि ओम पूतना जीवित हराय नमः। एतानि तुलसीपत्राणि ओम सक्तासुरभञ्जनाय नमः। एतानि तुलसीपत्राणि ओम नंदव्रजनादिने नमः। एतानि तुलसीपत्राणि ओम सच्चिदानंद विग्रहाय नमः। एतानि तुलसीपत्राणि ओम नवनीत नवाहराय नमः। एतानि तुलसीपत्राणि ओम नवनीत विलिप्तांगाय नमः। एतानि तुलसीपत्राणि ओम नवनीत नटाय नमः। एतानि तुलसीपत्राणि ओम अनघाय नमः। एतानि तुलसीपत्राणि ओम नवनीत नवाहराय नमः। एतानि तुलसीपत्राणि ओम मुचकुंद प्रसारकाय नमः। एतानि तुलसीपत्राणि ओम षोडस्त्री सहस्रेशाय नमः। एतानि तुलसीपत्राणि ओम त्रिभंगी मधुराकृताय नमः। एतानि तुलसीपत्राणि ओम सुखवाग्वृदाब्धिनद्वे नमः। एतानि तुलसीपत्राणि ओम गोविंदाय नमः। एतानि तुलसीपत्राणि ओम योगिनां पतये नमः। एतानि तुलसीपत्राणि ओम वत्सवाटचराय नमः। एतानि तुलसीपत्राणि ओम अनंताय नमः। एतानि तुलसीपत्राणि ओम धेनुकासुरभञ्जनाय नमः। एतानि तुलसीपत्राणि ओम त्रिविकृतनावर्ताय नमः। एतानि तुलसीपत्राणि यमलार्जुन ओम यमलार्जुनभञ्जनाय नमः। एतानि तुलसीपत्राणि ओम एतानि तुलसीपत्राणि ओम उत्तालतालभित्रे नमः। एतानि तुलसीपत्राणि ओम तमालश्यामलाकृताय नमः। एतानि तुलसीपत्राणि ओम गोपगोपीश्वराय नमः। एतानि तुलसीपत्राणि ओम योगिने नमः। एतानि तुलसीपत्राणि ओम कोटिसूर्यसमप्रभाय नमः। एतानि तुलसीपत्राणि ओम इलापतये नमः। एतानि तुलसीपत्राणि ओम परस्मै ज्योतिषे नमः। एतानि तुलसीपत्राणि ओम यद्वेन्द्राय नमः। एतानि तुलसीपत्राणि ओम यदुद्वहाय नमः। एतानि तुलसीपत्राणि ओम वनमालिने नमः। एतानि तुलसीपत्राणि ओम पीतवाससे नमः। एतानि तुलसीपत्राणि ओम पारिजातपहारकाय नमः। एतानि तुलसीपत्राणि ओम गोवर्धनाचलोदधत्रे नमः। एतानि तुलसीपत्राणि ओम गोपालाय नमः। एतानि तुलसीपत्राणि ओम सर्वपालकाय नमः। एतानि तुलसीपत्राणि ओम अजाय नमः। एतानि तुलसीपत्राणि ओम निरंजनाय नमः। एतानि तुलसीपत्राणि ओम कामजनकाय नमः। एतानि तुलसीपत्राणि ओम कंजलोचनाय नमः। एतानि तुलसीपत्राणि ओम मधुग्ने नमः। एतानि तुलसीपत्राणि ओम मधुरानाथाय नमः। एतानि तुलसीपत्राणि ओम द्वारकानायकाय नमः। एतानि तुलसीपत्राणि ओम बलिने नमः। एतानि तुलसीपत्राणि ओम वृंदावनसंचारिणे नमः। एतानि तुलसीपत्राणि ओम वृंदावन तुलसीदामभूषणाय नमः। एतानि तुलसीपत्राणि ओम शमन्तकमणे धात्रे नमः। एतानि तुलसीपत्राणि ओम नरनारायणात्मकाय नमः। एतानि तुलसीपत्राणि ओम लक्ष्मीनारायणाय नमः। एतानि तुलसीपत्राणि ओम कुब्जाकृष्टाम्बधराय नमः। एतानि तुलसीपत्राणि ओम योगिने नमः। एतानि तुलसीपत्राणि ओम परमपुरुषाय नमः। एतानि तुलसीपत्राणि ओम मुष्टिकासुरचाणूरमल्लयुधविशारदाय नमः। एतानि तुलसीपत्राणि ओम संसारवैरिणे नमः। एतानि तुलसीपत्राणि ओम कंसारये नमः। एतानि तुलसीपत्राणि ओम मूलारये नमः। एतानि तुलसीपत्राणि ओम नरकांतकाय नमः।
एतानि तुलसीपत्राणि ओम अनादि ब्रह्मचारिणे नमः। एतानि तुलसीपत्राणि ओम कृष्ण व्यासनकर्षकाय नमः। एतानि तुलसीपत्राणि ओम दुर्योधन कुलांतकाय नमः। एतानि तुलसीपत्राणि ओम शिशुपालशिरच्छिद्रे नमः। एतानि तुलसीपत्राणि ओम गिरिराप्रवर्धाय नमः। एतानि तुलसीपत्राणि ओम विश्वरूपाय नमः। एतानि तुलसीपत्राणि ओम सत्यवाचे नमः। एतानि तुलसीपत्राणि ओम सत्यसंकल्पाय नमः। एतानि तुलसीपत्राणि ओम सत्यभामर्ताय नमः। एतानि तुलसीपत्राणि ओम जैने नमः। एतानि तुलसीपत्राणि ओम सुभद्रापूर्वजाय नमः। एतानि तुलसीपत्राणि ओम विष्णवे नमः। एतानि तुलसीपत्राणि ओम विष्णुमुक्तिप्रदायकाय नमः। एतानि तुलसीपत्राणि ओम जगद्गुरुवे नमः। एतानि तुलसीपत्राणि ओम जगन्नाथाय नमः। एतानि तुलसीपत्राणि ओम वेणुनादविशारदाय नमः। एतानि तुलसीपत्राणि ओम वृषभासुरविध्वंसिने नमः। एतानि तुलसीपत्राणि एतानि तुलसीपत्राणि ओम बाणासुरकरान्तकाय नमः। एतानि तुलसीपत्राणि ओम युधिष्ठिरप्रतिष्ठात्रे नमः। एतानि तुलसीपत्राणि ओम बर्हिबर्हावतसकाय नमः। एतानि तुलसीपत्राणि ओम पार्थसारथये नमः। एतानि तुलसीपत्राणि ओम अव्यक्ताय नमः। एतानि तुलसीपत्राणि ओम गीतामृतमहोदये नमः। एतानि तुलसीपत्राणि ओम कालीयफणिमाणिक्य श्रीरञ्जित श्रीफलाम्बुजाय नमः। एतानि तुलसीपत्राणि ओम दामोदराय नमः। एतानि तुलसीपत्राणि ओम यज्ञभोक्त्रे नमः। एतानि तुलसीपत्राणि ओम दानवेन्द्रविनाशकाय नमः। एतानि तुलसीपत्राणि ओम नारायणाय नमः। एतानि तुलसीपत्राणि ओम एतानि तुलसीपत्राणि ओम पन्नगासनवाहनाय नमः। एतानि तुलसीपत्राणि ओम परब्रह्मणे नमः। एतानि तुलसीपत्राणि ओम नारायणाय नमः। एतानि तुलसीपत्राणि ओम पन्नगासनवाहनाय नमः। एतानि तुलसीपत्राणि ओम जलक्रीडा समासक्त गोपी वस्त्रपहारकाय नमः। एतानि तुलसीपत्राणि ओम तीर्थपादाय नमः। एतानि तुलसीपत्राणि ओम वेदवेद्याय नमः। एतानि तुलसीपत्राणि ओम दयानिधये नमः। एतानि तुलसीपत्राणि ओम सर्वदेवात्मकाय नमः। एतानि तुलसीपत्राणि ओम सर्वग्रहरूपिणे नमः। एतानि तुलसीपत्राणि ओम परात्पराय नमः। जय श्री। एतानि तुलसीपत्राणि ओम व्रजनिधये नमः। एतानि तुलसीपत्राणि ओम किशोर किशोर्याय नमः। एतानि तुलसीपत्राणि ओम लक्ष्मी नरसिंहाय नमः। एतानि तुलसीपत्राणि ओम बालगोपालाय नमः। एतानि तुलसीपत्राणि ओम गिरिगोवर्धनाय नमः। एतानि तुलसीपत्राणि ओम लक्ष्मीनारायणाय नमः। एतानि तुलसीपत्राणि ओम तुलसीशालिग्रामाय नमः। एतानि तुलसीपत्राणि ओम तुलसीशालिग्रामाय नमः। एतानि पुष्पाणि ओम तुलसीशालिग्रामाय नमः। एतानि तुलसीपत्राणि एतानि पुष्पाणि ओम तुलसीशालिग्रामाय नमः। एतानि तुलसीपत्राणि ओम गोविन्दाय हरिये नमः। एतानि तुलसीपत्राणि ओम किशोर किशोर्याय नमः। एतानि पुष्पाणि ओम तुलसीशालिग्रामाय नमः। एतानि तुलसीपत्राणि ओम लक्ष्मीनारायणाय नमः। एतानि तुलसीपत्राणि एतानि पुष्पाणि ओम गोवर्धनाय नमः। एतानि तुलसीपत्राणि ओम गोपालाय नमः। जय गुरुदेव भगवान की जय। एतानि पुष्पाणि विष्णु परंपराय नमः। तुलसी बेचने